श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। भूमौ सुतनुमासीनां नियतामिव तापसीं भूमौ सुतनुमासीनां नियतामिव तापसीं निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव भूमौ सुतनुमासीनां नियतामिव तापसीं निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव। शोकजालेन महता विततेन न राजति शोकजालेन महता विततेन न राजति संसक्तां धूमजालेन शिखामिव विभावसोः संसक्तां धूमजालेन शिखामिव विभावसोः शोकजालेन महता विदतेन न राजति संसक्तां धूमजालेन शिखामिव विभावसोः। तां स्मृतिमिव संदिग्धां रिद्धिं निपतितामिव तां स्मृतिमिव संदिग्धां रिद्धिं निपतितामिव विहतामिव च श्रद्धां आशां प्रतिहतामिव विहतामिव च श्रद्धां आशां प्रतिहतामिव तां स्मृतिमिव संदिग्धां वृद्धिं निपतितामिव विहतामिव च श्रद्धाम् आशां प्रतिहतामिव। सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषामिव सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषामिव अभूतेनापवादेन कीर्तिं निपतितामिव अभूतेनापवादेन कीर्तिं निपतितामिव सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषामिव अभूतेनापवादेन कीर्तिं निपतितामिव। रामोपरोधव्यतितां रक्षोहरणकर्षितां रामोपरोधव्यतितां रक्षोहरणकर्षितां अबलां मृगशाभाक्षीं वीक्षमाणां समन्ततः अबलां मृगशाभाक्षीं वीक्षमाणां समन्ततः रामोपरोधव्यतितां रक्षोहरणकर्षिताम् अबलां मृगशाभाक्षीं वीक्षमाणां समन्ततः बाष्पाम्बुपरिपूर्णेन कृष्णवक्त्राक्षिपक्ष्मणा बाष्पाम्बुपरिपूर्णेन कृष्णवक्त्राक्षिपक्ष्मणा वदनेन प्रसन्नेन
वदनेन प्रसन्नेन निश्वसन्तीं पुनः पुनः निश्वसन्तीं पुनः पुनः वदनेन प्रसन्नेन वदनेन प्रसन्नेन निश्वसन्तीं पुनः पुनः निश्वसन्तीं पुनः पुनः बाष्पाम्बुपरिपूर्णेन कृष्णवक्त्राक्षिपक्ष्मणा वदनेन प्रसन्नेन निश्वसन्तीं पुनः पुनः मलपङ्कधरां दीनां मलपङ्कधरां दीनां मण्डनार्हाममण्डितां मण्डनार्हाममण्डितां मलपङ्कधरां दीनां मलपङ्कधरां दीनां मण्डनार्हाममण्डितां मण्डनार्हाममण्डितां प्रभां नक्षत्रराजस्य प्रभां नक्षत्रराजस्य कालमेघैरिवावृतां कालमेघैरिवावृतां प्रभां नक्षत्रराजस्य प्रभां नक्षत्रराजस्य कालमेघैरिवावृतां कालमेघैरिवावृतां मलपङ्कधरां दीनां मण्डनार्हाममण्डितां प्रभां नक्षत्रराजस्य कालमेघैरिवावृतां तस्य सन्दिदिहे बुद्धिः तस्य सन्दिदिः बुद्धिः मुहुः सीतां निरीक्ष्यतु मुहुः सीतां निरीक्ष्यतु तस्य सन्दिदिहे बुद्धिः तस्य सन्दिदिः बुद्धिः मुहुः सीतां निरीक्ष्यतु मुहुः सीतां निरीक्ष्यतु आम्नायानामयोगेन आम्नायानामयोगेन विद्यां प्रशिथिलामिव विद्यां प्रशिथिलामिव आम्नायानामयोगेन आम्नायानामयोगेन विद्यां प्रशिथिलामिव विद्यां प्रशिथिलामिव तस्य सन्दिदिः बुद्धिः मुहुः सीतां निरीक्ष्यतु आम्नायानामयोगेन विद्यां प्रशिथिलामिव दुःखेन बुबुधे सीतां दुःखेन बुबुधे सीतां हनुमान् अनलङ्कृतां हनुमानलङ्कृतां दुःखेन बुबुधे सीतां दुःखेन बुबुधे सीतां हनुमान् अनलङ्कृतां हनुमानलङ्कृतां संस्कारेण यथा हीनां संस्कारेण यदा हीनां वाचम् अर्थान्तरं गतां वाचम् अर्थान्तरं गतां संस्कारेण यथा हीनां संस्कारेण यदा हीनां वाचम् अर्थान्तरं गतां वाचम् अर्थान्तरं गतां दुःखेन बुबुधे सीतां हनुमानलङ्कृतां संस्कारेण यथा हीनां वाचम् अर्थान्तरं गतां तां समीक्ष्य विशालाक्षीं तां समीक्ष्य विशालाक्षीं राजपुत्रीमनिन्दितां राजपुत्रीमनिन्दितां तां समीक्ष्य विशालाक्षीं तां समीक्ष्य विशालाक्षीं राजपुत्रीमनिन्दितां राजपुत्रीमनिन्दितां तर्कयामास सीतेति तर्कयामास सीतेति कारणैरुपपादिभिः कारणैरुपपादिभिः तर्कयामास सीतेति तर्कयामास सीतेति कारणैरुपपादिभिः कारणैरुपपादिभिः तां समीक्ष्य विशालाक्षीं राजपुत्रीमनिन्दितां तर्कयामास सीतेति कारणैरुपपादिभिः वैदेह्यायानि चाङ्गेषु वैदेह्यायानि चाङ्गेषु तदा रामोन्मकीर्तयत् तदा रामोन्वकीर्तयत् वैदेह्यायानि चाङ्गेषु वैदेह्यायानि चाङ्गेषु तदा रामोन्मकीर्तयत् तदा रामोन्वकीर्तयत् तान्याभरणजालानि तान्याभरणजालानि गात्रशोभीन्यलक्षयत् गात्रशोभीन्यलक्षयत् तान्याभरणजालानि तान्याभरणजालानि गात्रशोभीन्यलक्षयत् गात्रशोभीन्यलक्षयत् वैदेह्यायानि चाङ्गेषु तदा रामोन्वकीर्तयत् तान्याभरणजालानि गात्रशोभीन्यलक्षयत्
सुकृतौ कर्णवेष्टौ च सुकृतौ कर्णवेष्टौ च स्वदंष्ट्रौ च सुसंस्थितौ स्वदंष्ट्रौ च सुसंस्थितौ सुकृतौ कर्णवेष्टौ च सुकृतौ कर्णवेष्टौ च स्वदंष्ट्रौ च सुसंस्थितौ स्वदंष्ट्रौ च सुसंस्थितौ मणिविद्रुमचित्राणि मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च हस्तेष्वाभरणानि च मणिविद्रुमचित्राणि मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च हस्तेष्वाभरणानि च सुकृतौ कर्णवेष्टौ च स्वदंष्ट्रौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि चिरयुक्तत्वात् श्यामानि चिरयुक्तत्वात् तथा संस्थानवन्ति च तथा संस्थानवन्ति च श्यामानि चिरयुक्तत्वात् श्यामानि चिरयुक्तत्वात् तथा संस्थानवन्ति च तथा संस्थानवन्ति च तान्येवैतानि मन्येऽहम् तान्येवैतानि मन्येऽहम् यानि रामोन्मकीर्तयत् यानि रामोन्मकीर्तयत् तान्येवैतानि मन्येऽहम् तान्येवैतानि मन्येऽहम् यानि रामोन्मकीर्तयत् यानि रामोन्मकीर्तयत् श्यामानि चिरयुक्तत्वात् तथा संस्थानवन्ति च तान्येवैतानि मन्येऽहम् यानि रामोन्मकीर्तयत् तत्र यान्यवहीनानि तत्र यान्यवहीनानि तान्यहं नोपलक्ष्ये तान्यहं नोपलक्ष्ये तत्र यान्यवहीनानि तत्र यान्यवहीनानि तान्यहं नोपलक्ष्ये तान्यहं नोपलक्ष्ये यान्यस्यानावहीनानि यान्यस्यानावहीनानि तानि मानि न संशयः तानि मानि न संशयः यान्यस्यानावहीनानि यान्यस्यानावहीनानि तानि मानि न संशयः तानि मानि न संशयः तत्र यान्यवहीनानि तान्यहं नोपलक्ष्ये यान्यस्यानावहीनानि तानि मानि न संशयः पीतं कनकपट्टाभं पीतं कनकपट्टाभं स्रस्तं तद्वसनं शुभं सस्रं तद्वसनं शुभं पीतं कनकपट्टाभं पीतं कनकपट्टाभं स्रस्तं तद्वसनं शुभं स्रस्तं तद्वसनं शुभम् उत्तरीयं नगासक्तम् उत्तरीयं नगासक्तं तदा दृष्टं प्लवङ्गमैः तदा दृष्टं प्लवङ्गमैः उत्तरीयं नगासक्तम् उत्तरीयं नगासक्तं तदा दृष्टं प्लवङ्गमैः तदा दृष्टं प्लवङ्गमैः पीतं कनकपट्टाभं स्रस्तं तद्वसनं शुभम् उत्तरीयं नगासक्तं तदा दृष्टं प्लवङ्गमैः भूषणानि विचित्राणि भूषणानि विचित्राणि दृष्टानि धरणीतले दृष्टानि धरणीतले भूषणानि विचित्राणि भूषणानि विचित्राणि दृष्टानि धरणीतले दृष्टानि धरणीतले अनयैवापविद्धानि अनयैवापविद्धानि स्वनवन्ति महान्ति च स्वरवन्ति महान्ति च अनयैवापविद्धानि अनयैवापविद्धानि स्वनवन्ति महान्ति च स्वरवन्ति महान्ति च भूषणानि विचित्राणि दृष्टानि धरणीतले अनयैवापविद्धानि स्वनवन्ति महान्ति च इदं चिरगृहीतत्वाद् इदं चिरगृहीतत्वात् वसनं क्लिष्टवत्तरम् वसनं क्लिष्टवत्तरम् इदं चिरगृहीतत्वाद् इदं चिरगृहीतत्वात् वसनं क्लिष्टवत्तरम् वसनं क्लिष्टवत्तरम् तथापि नूनं तद्वर्णम् तथापि नूनं तद्वर्णम् तथा श्री
श्रीमद्यथेतरत् तथा श्रीमद्यतेतरत् तथापि नूनं तद्वर्णम् तदापि नूनं तद्वर्णम् तथा श्रीमद्यथेतरत् तथा श्रीमद्यतेतरत् इदं चिरगृहीतत्वात् वसनं क्लिष्टवत्तरम् तथापि नूनं तद्वर्णम् तथा श्रीमद्यतेतरत् इयं कनकवर्णाङ्गी इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया रामस्य महिषी प्रिया इयं कनकवर्णाङ्गी इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया रामस्य महिषी प्रिया प्रनष्टापि सती यास्य प्रणष्टापि सतीयास्य मनसो न प्रणश्यति मनसो न प्रणश्यति प्रनष्टापि सती यास्य प्रणष्टापि सतीयास्य मनसो न प्रणश्यति मनसो न प्रणश्यति इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया प्रणष्टापि सतीयास्य मनसो न प्रणश्यति इयं सा यत्कृते रामः इयं सा यत्कृते रामः चतुर्भिः परितप्यते चतुर्भिः परितप्यते इयं सा यत्कृते रामः इयं सा यत्कृते रामः चतुर्भिः परितप्यते चतुर्भिः परितप्यते कारुण्येन नृशंस्येन कारुण्येन नृशंसेन शोकेन मदनेन च शोकेन मदनेन च कारुण्येन नृशंसेन कारुण्येन नृशंसेन शोकेन मदनेन च शोकेन मदनेन च इयं सा यत्कृते रामः चतुर्भिः परितप्यते कारुण्येन नृशंसेन शोकेन मदनेन च स्त्रीप्रनष्टेति कारुण्यात् श्रीप्रणश्येति कारुण्यात् आश्रितेत्या नृशंस्यतः आश्रितेत्या नृशंस्यतः स्त्रीप्रणष्टेति कारुण्यात् श्रीप्रणश्येति कारुण्यात् आश्रितेत्या नृशंस्यतः आश्रितेत्या नृशंस्यतः पत्नी नष्टेति शोकेन पत्नी नष्टेति शोकेन प्रियेति मदनेन च प्रियेति मदनेन च पत्नी नष्टेति शोकेन पत्नी नष्टेति शोकेन प्रियेति मदनेन च प्रियेति मदनेन च स्त्रीप्रणष्टेति कारुण्यात् आश्रितेत्या नृशंसयः पत्नी नष्टेति शोकेन प्रियेति मदनेन च अस्या देव्या यथा रूपम् अस्या देव्या यथा रूपम् अङ्गप्रत्यङ्गसौष्ठवम् अङ्गप्रत्यङ्गसौष्ठवम् अस्या देव्या यथा रूपम् अस्या देव्या यथा रूपम् अङ्गप्रत्यङ्गसौष्ठवम् अङ्गप्रत्यङ्गसौष्ठवम् रामस्य च यथा रूपम् रामस्य च यथा रूपम् तस्येयम् असितेक्षण तस्येयम् असितेक्षणा रामस्य च यथा रूपम् रामस्य च यथा रूपम् तस्येयम् असितेक्षण तस्येयम् असितेक्षणा अस्या देव्या यथा रूपम् अङ्गप्रत्यङ्गसौष्ठवम् रामस्य च यथा रूपम् तस्येयम् असितेक्षणा अस्या देव्या मनस्तस्मिन् अस्या देव्या मनस्तस्मिन् तस्य चास्यां प्रतिष्ठितम् तस्य चास्यां प्रतिष्ठितम् अस्या देव्या मनस्तस्मिन् अस्या देव्या मनस्तस्मिन् तस्य चास्यां प्रतिष्ठितम् तस्य चास्यां प्रतिष्ठितम् तेनेयं स च धर्मात्मा तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति मुहूर्तमपि जीवति तेनेयं स च धर्मात्मा तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति मुहूर्तमपि जीवति अस्या देव्या मनस्तस्मिन् तस्य चास्यां प्रतिष्ठितम् तेनेयं स च धर्मात्मा
मुहूर्तमपि जीवति दुष्करं कृतवान् रामः दुष्करं कृतवान् रामः हीनो यदनयाः प्रभुः हीनो यदनया प्रभुः दुष्करं कृतवान् रामः दुष्करं कृतवान् रामः हीनो यदनयाः प्रभुः हीनो यदनया प्रभुः धारयत्यात्मनो देहं धारयत्यात्मनो देहं न शोकेनावसीदति न शोकेनावसीदति धारयत्यात्मनो देहं धारयत्यात्मनो देहं न शोकेनावसीदति न शोकेनावसीदति दुष्करं कृतवान् रामः हीनो यदनया प्रभुः धारयत्यात्मनो देहं न शोकेनावसीदति एवं सीतां तदा दृष्ट्वा एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः हृष्टः पवनसम्भवः एवं सीतां तदा दृष्ट्वा एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः हृष्टः पवनसम्भवः जगाम मनसा रामं जगाम मनसा रामं प्रशशंस च तं प्रभुं प्रशंस च तं प्रभुं जगाम मनसा रामं जगाम मनसा रामं प्रशशंस च तं प्रभुं प्रशंस च तं प्रभुम् एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामं प्रशंस च तं प्रभुम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे सीतोपलम्भो नाम पञ्चदश सर्गः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः जानकीकान्तस्मरणं